सनानाकुसुमैः कीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ समहार्णवः पुष्पौघेणानुबद्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिरुदिताभिरिवाम्बरम् तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविवपन्नगौ पिबन्निव बभौ श्रीमान् सोर्मिजालं महार्णवम् पिपासुरिव चाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशे ते पर्वतस्था विवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहती परिमण्डले चक्षुषी सम्प्रकाशे ते चन्द्रसूर्या विवोदितौ मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टं यथा तत्सूर्यमण्डलम् लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंष्ट्रोनिलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्फिग्देशेनाभिताम्रेण रराजस महाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरम् कक्षान्तरगतो वायुर्जीवूत इव गर्जति खे यथा निपतत्युल्का ह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्षया बध्यमानया उपरिष्टाच्छरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासीत्तदा कपिः यं यं देशं समुद्रस्य जगाम स महाकपिः ससतस्योरुवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानामुरसा शैलवर्ष्मणाम् अभिघ्नं स्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशम् विकर्षन् नूर्मिजालानि बृहन्ति लवणाम्भसि पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी मेरुमन्दरसङ्काशान् उद्धतान् स महार्णवे अतिक्रामन्महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं स जलदं तदा अम्बरस्थं बिबभ्राज शारदाभ्रमिवाततम् तिमिनक्रझषाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणाम् प्लवमानं समीक्ष्याथ भुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मेनिरे 10 योजनविस्तीर्णास्त्रिंशद्योजनमायता छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया वितता लवणाम्भसि शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानां पक्षिराज इव व्रजन् हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्ठकानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे
प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानं दुतं दृष्ट्वा प्लवङ्गं त्वरितं तदा ववुर्षुः पुष्पवर्षाणि देवगन्धर्वदानवाः ततापनहितं सूर्यः प्लवन्तं वानरोत्तमं सिषेवे च तदा वायुरामकार्यार्थसिद्धये ऋषयस्तुष्टुभुश्चैनं प्लवमानं विघासया जगुश्च देवगन्धर्वाः प्रशंसन्तो बहुजसं नागाश्च तुष्टुभुर्यक्षा रक्षांसि विबुधाः खगाः प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्थी चिन्तयामाससागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायं नावसीदितुमर्हति तथा मया विधातव्यं विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखेनातिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्छन्नमम्भसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमं त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठपरिघः सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वाम् उत्तिष्ठ गिरिसत्तम स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् हनूमान् रामकार्यार्थं भीमकर्मा खमाप्लुतः तस्य साह्यं मया कार्यम् इक्ष्वाकुकुलवर्तिनः मम हीक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं ननः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सतां मञ्जुमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठ तिष्ठ त्वेष कपिस्त्वयि अस्माकमतिथिश्चैव पूज्यश्च प्लवतां वरः चामीकरमहानाभदेवगन्धर्वसेवित हनूमांस्त्वयि विश्रान्तस्ततः शेषं गमिष्यति काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च निवासनं श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यनाभो मैनाको निशम्यलवणाम्भसः उत्पपातजलात्तूर्णं महाद्रुमलतायुतः ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भनिभैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः आलिखद्भिरिवाम्बरम् तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत्काञ्चनप्रभम् जातरूपमयैः शृङ्गैर्भ्राजमानैः स्वयं प्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः तमुत्थितमसङ्गेन हनूमानग्रतस्थितम् मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रितमत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः सतदापातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगं जगर्ष च ननन्द च